वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। साक्षात्कृतं दयानन्दं परमार्थस्वरूपिणम् तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपद्धये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणम् प्रोक्तम् तस्मै पाणिनये नमः। वाक्यकारम् वररुचिम् भाष्यकारम् पतञ्जलिम् पाणिनिम् सूत्रकारम् च प्रणतोऽस्मि मुनित्रयम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अल्पाक्षरम् असन्दिग्धम् सारवद्विश्वतोमुखम् अल्पाक्षरं संदिग्धं सारवद्विश्वतोमुखम् अस्तोभम् अनवद्यम् च सूत्रम् सूत्रविदो विदुः। अस्तोभमनवद्यं च सूत्रं सूत्रविदो विदुः। उक्तानुक्तदुरुक्तानाम् चिन्ता यत्र प्रवर्तते उक्तानुक्तादुरुक्तानां चिन्ता यत्र प्रवर्तते तम् ग्रन्थम् वार्तिकम् प्राहुः वार्तिकज्ञामनीषिणः। तं ग्रन्थं वार्तिकं प्राहुः वार्तिकज्ञामनीषिणः। प्रत्ययाशिवसूत्राणि आदेशा आगमस्तथा प्रत्ययाः शिवसूत्राणि आदेशागमास्तथा धातुपाठो गणपाठ उपदेशाः प्रकीर्तिताः। न तु पाठो गणपाठोपदेशात् प्रकीर्तिताः। अथ तृतीयोऽध्यायः प्रथमः पादः। तृतीयोऽध्यायः प्रथमः पादः। हेतुमति च हेतुमति च खण्ड्वादिभ्यो यक् खण्ड्वादिभ्यो यक् उपोधूप्त्वविच्छिपनिपनिभ्य आयः उपोधूपविचित्फणिपनिभ्य आयः ऋतेरीयङ् उदरीयं कमेर्णिङ् कमीर्णिम् आयादय आर्धधातुके वा आयादाय आर्धधातुके वा सनाद्यन्ता धातवः नाद्यन्ता धातवः स्यथासील् लुटोः यथासि लुरलुटोः सिब्बगुलं लेटी बहुलं लेति कास् प्रत्ययादावमन्त्रे लिटि कास् प्रत्ययादाममन्त्रे लुटि इजादेश गुरुमतो नृच्छः जादेश्च गुरुमतो नृच्छः दयायासश्च अयायासश्च उषविदजागृभ्योऽन्यतरस्याम् क्षविद्
उषविदजागृभ्योऽन्यतरस्याम् ह्रीह्रीभृहुवां श्लुवच्च ये हृभ्रेहुगां श्लुवच्च क्रञ्चानुप्रयुज्यते लिटि कृञ्जानुप्रयुज्यते लते विदां कुर्वन्त्वित्यन्यतरस्याम् दिवं कुर्वन् त्वत्यन्यतरस्याम् अभ्युत्सादयां प्रजनयां चिकयां रमयामकः पावयां क्रियाद् विदामकृन्निति छन्दसि अभ्युत्सादयां प्रजानयं चिकयं रमयामखः पावयां क्रियाद्विदामक्रान्नित् छन्दसि श्लीलुङि क्लीङि श्लेघेसि च श्लेहिसि च शलैकुपधादनिटक्सः शलैकुपधानि ठः क्षः श्लिश आलिङ्गने श्लिश आलिङ्गने ददृशः दृशः निश्रीद्रुसृभ्यःकर्तरीक्षम् नेश्रेद्रुस्तुभ्यः कर्तरिच्छन् विभाषाद्धेष्व्योः भाषाढेतेष्वयोः तुपेश्छन्दसि छन्दसि वाभ्राशब्लाशभ्रमुक्रमु क्लमुतसि त्रुटिलशः वा भ्रश ब्लाश भ्रमुक्रमु क्लमुत्रसि त्रुटिलशः यशोनुपसर्गात् यशोनुपसर्गात् संयसश्च यशश्च ज्ञाजनोर्जा जाजनोर्ज विधिर्गुणः दीर्घुणः होतश्यनि होतशनि अनिदितां हलः उपदायाः इति अनि अनिदितां हल उपधायाः क्ङिचि क्ङिति ग्रहीज्यावयि व्यधि वष्टि विचति पृच्छति पृच्छति भृज्यतीनाम् इति च ग्रहीज्या वै व्यधि वष्टि विचति वृश्चति पृच्छति भृजतीनां नीति च क्षमामष्टानां दीर्घश्यनि क्षमामष्टानं दीर्घश्यनि दिवादिगण धातूनां सार्वधातुक लकार रूपाणि वयं पश्यन्तः स्म। तत्र विशेषधातवः सन्ति। तेषां रूपसिद्ध्यर्थम् एतानि सूत्राणि प्रयोक्तव्यानि। अत्र यानि सूत्राणि वर्तन्ते तानि विशेषधातूनां कृते प्रयुक्तानि सूत्राणि। अन्येषां धातूनां तत् विषये शन् प्रत्ययं योजयित्वा शन् प्रत्ययेन अङ्गकार्यं धातोः यदि इगन्तः वा अथवा ह्रस्वैकपदायः अङ्गकार्यं न भवति, केवलं प्रत्ययं योजयित्वा रूपं सिद्ध्यति। किन्तु अत्र ये यानि सूत्राणि सन्ति तेन धातुषु तेन धातोः किञ्चित् विशेष धातुषु किञ्चित् विशेष परिवर्तनम् अथवा अङ्गकार्यं भवति।
उदाहरणार्थम् अत्र प्रथमसूत्रं वा राशब्लाश एतत् सूत्रं पूर्वं दृष्टमेव। तत्र भ्रमो क्रमो क्लमोत्रसि इति त्रयः धातवः दिवादिगण धातवः। तेन किं भवति? षित् प्रत्यये परे ब्रह्म धातुः शमाम् अष्टानां ब्रह्म धातुः शमादि अन्तर्गणे वर्तते। तेन शन् प्रत्यये परे शमाम् अष्टानां शनि इति सूत्रेण दीर्घत्वं भवति। अतः ब्रह्म प्लस् शन् ब्राम् इति रूपं ब्राह्म्य। विकल्पेन शप् प्रत्ययः भवति। तत्र ब्रह्म प्लस् शप् प्लस् तिप् ब्रह्मति इति ब्रह्मो क्लमु त्रसि इति एतेषां रूपाणि तद् दृष्टवन्तः। क्लम् धातोः विषये तत्र स्टिवु क्लमु चमाम् इति विशेषसूत्रम् अस्ति शिति प्रत्यये परे। तेन क्लम् प्लस् शन् अथवा क्लम् प्लस् शप् दीर्घत्वं भवति एव। तेन क्लाम इति रूपं क्लाम्यति क्लामति। त्रस् धातोः शन् विकल्पेन भवति। अतः शप् अपि भवति। तेन त्रस्य त्रस इति रूपाणि। एतानि सर्वाणि अस्माभिः पूर्वं दृष्टानि। तद्वत् एव यस् धातोः अनुपसर्गात् यस् धातोः शन् प्रत्ययः विकल्पेन भवति। अतः शप् अपि भवति। तेन रूपद्वयं यस्यति यसति इति रूपम्। तत्र एकं नियमनसूत्रमपि अस्ति। सम्पूर्वक संयसश्च इति सूत्रेण सम्पूर्वक यस् धातोः अपि शन् विकल्पेन भवति। तेन रूपद्वयं संयस्यति संयसति इति। यदि अन्य उपसर्गः भवति तर्हि विकल्पः न विधीयते। केवलं सम् उपसर्गिक यस् धातोः एव शन् प्रत्ययस्य विकल्पत्वम् अस्ति। अनन्तरं जन् धातुः न्याजनोर्जा इति सूत्रेण षित् प्रत्यये परे जन् धातोः स्थाने जा आदेशः भवति। जा प्लस् शन् जाय आत्मनेपदी धातुः अतः ते। मितेर्गुणः इति सूत्रे मिद् धातोः यद्यपि शन् प्रत्ययः सार्वधातुक अपित् प्रत्ययः भवति तथापि अङ्गकार्यं भवति। तेन मेद् इति रूपं मेद्यति। तदनन्तरं दो शो चो शो इति एते धातवः ओतशनि इति सूत्रेण धातोः ओकारस्य शन् प्रत्यये परे लोपः भवति। लोपं कृत्वा यति श्यति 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 इति रूपाणि। तदनन्तरं व्यद् धातुः सम्प्रसारण धातुः व्यद् धातुः शन् प्रत्ययं योजयित्वा सार्वधातुक अपित् शन् अथवा ङित्वत् तेन ङिति प्रत्यये परे सम्प्रसारणं भवति। सम्प्रसारणं कृत्वा विद् इति रूपं विद्यति विद्यतः विद्यन्ति। तदनन्तरं शमादि अन्तर्गणः अस्ति। अस्मिन् गणे शन् प्रत्ययं योजयित्वा धातौ यः अकारः विद्यते तस्य दीर्घत्वं भवति। शम् तत्र अकारस्य दीर्घत्वं कृत्वा शाम्यति। तद्वत् तं धातु ताम्यति दं धातु दाम्यति श्रम श्राम्यति। ब्रह्मो तद् पूर्वं दृष्टमेव भ्राम्यति इति रूपम्। शप् प्रत्ययं योजयित्वा भवति इति अन्यरूपमपि अस्ति। क्षमो धातुः क्षाम्यति क्लमो क्लाम्यति क्लामति। स्टिवु क्लमां च मां शिति प्रत्यये परे दीर्घत्वं भवति एव। यद्यपि एषः धातुः शमादि अन्तर्गणे वर्तते तथापि शमामष्टां शनि सूत्रेण दीर्घत्वं न भवति धातोः। किन्तु क्लमो स्टिवु क्लमो शमां शिति सूत्रेण एव दीर्घः भवति दीर्घत्वम्। मदी इति अन्यः धातुः अन्तिमधातुः अस्ति। अस्मिन् गणे मध्य माद्यति इति रूपम्। एते सर्वे विशेष धातवः। 1 नंबर 2 विशेष धातवः।
वदतु। अ, द्वादिगणे ओडन्त ओडन्तदातवः चत्वारि सन्ति केवलं। केवलं चत्वारः धातवः एव दिवादिगणे ओकारान्तदातवः चत्वारः एव सन्ति। धातुपाठे अस्माभिः दृष्टं चत्वारः एव धातवः सन्ति। अत्र एतत् स्मर्तव्यम्। ओकारः धातोः ओकारान्तः, ओकारः न तु इत्वर्णः, न तु ओदित् धातुः, ओकारान्त धातुः, न तु ओदित्। ओ इत् वर्णः न। यदि धातुः ओदित् भवति तर्हि तद् ओकारः इत्वर्णेन किमर्थम् उक्तं दीयते धातोः इति, तत्र प्रत्यये परे निष्ठातकारस्य नकारादेशः भवति, ओदितश्च इति सूत्रमस्ति। ओदित् ओकारः यस्मिन् धातुः इत् रूपेण वर्तते सः धातुः ओदित् धातुः, ओदित् धातोः निष्ठातकारस्य नकारादेशः भवति, ओदितश्च। यथा हृदाभ्यां निष्ठातो नः तश्च इति सूत्रेण निष्ठातकारस्य रेपान्त दकारान्त धातोः परः यः निष्ठाप्रत्ययः भवति तस्य तकारस्य नकारादेशः भवति। तद्वत् ओदितश्च ओदित् धातोः अपि तकारस्य नकारादेशः भवति। किन्तु अत्र ओकारः न तु इत् वर्णः, धातोः अङ्गम्, धातोः धातोः अङ्गम्। अङ्गम् इत्युक्ते तु अङ्गकार्यः, धातोः पार्ट् आफ् धातु, अवगम्यते? किन्तु अहं ओदन्त वदामि अदन्त वदामि। ओदन्त धातवः इति वक्तुं शक्यते। किमर्थं न? तु ओदित् ओदितः धातवः, ओदन्तः न तु ओदितः। अनन्तरं विशेष अत्र किमपि विशेषं नास्ति, किन्तु एतत् सूत्रं स्मर्तव्यम्। अस्माभिः दृष्टम्, अस्माकं सूत्रसङ्ख्या 137। किं तत्? लोरुपदायाः दीर्घः इकः। कृपया पश्यतु 8276 तदेव सूत्रम्। अस्माकं सूत्र आवली अस्ति किल, तत्र तं संख्या 137 सर्वोपदायाः दीर्घः इकः। रेपान्त वकारान्त धातोः परः हल् वर्णः अस्ति चेत् वकारान्तात् अथवा रेपान्तात् वकारान्तात्, अत्र एते सर्वे वकारान्त धातवः। वकारस्य पूर्ववर्णः यः इक् वर्णः तस्य दीर्घादेशः भवति। एर्वोरुपदायाः दीर्घः इकः किल, स्मर्यते किम्? किं स्मर्यते? स्मृतवान् किं सूत्रम्? वाचस्पति। आम् स्मरामि। स्मरामि। तेन किं भवति? दीव्य इति रूपं, दीव्यति, सीव्यति, श्रीव्यति, तद्वत् ष्टीव्यति इति। अत्र अस्माभिः उक्तमेव, ऋवोः रूपदाया दीर्घः इकः 8276 8277 हलिच। तेन सूत्रेण हलिच ऋवोः पदाया दीर्घः कुत्र भवति?
रेप पदस्य अन्ते धातोः रेपान्तवकारान्त धातोः यदि पदस्य अन्ते वर्तते तर्हि पदायाः इकः दीर्घः किन्तु अत्र द्यौ प्लस् शन् द्यौ अथवा स्यौ स्यौ ट्यौ तत् पदस्य अन्ते वकारः अस्ति परः अल् वर्णः शन् अलि च अल् वर्णः परवर्णः अतः अलि च इति सूत्रेण वकारान्तधातोः वकारान्तधातूनां द्यौस्यौ इत्यादि धातूनां परवर्णः यदि हल् वर्णः किमपि व्यञ्जनानि भवति तर्हि पूर्ववर्णः इक्वर्णः तस्य दीर्घत्वं भवति रेपान्तवकारान्तधातोः उपधाभूतस्य इक्वर्णस्य हल् वर्णे परे दीर्घादेशः भवति इति सूत्रेण ईव्यति सीव्यति द्विधातुः एव द्विवादिगणस्य प्रथमधातुः अतः एव द्विवादिः इति तस्य नाम गणस्य नाम किल दीव्यति सीव्यति द्यु प्लस् तिप् द्यु प्लस् शन् प्लस् तिप् द्यु प्लस् य अलि परे एते एते वकारान्तधातवः अल् वर्णः परः अस्ति तेन उपदा वर्णः इकारः इकारस्य दीर्घादेशः तेन दीव्यति सीव्यति स्रीव्यति ष्ठीव्यति तदेव विशेषः अत्र एतत् सूत्रं केवलम् अत्र न बहुत्र प्रयुज्यते अतः दिवादिगण कृते गणस्य कृते एतत् न तु विशेषसूत्रं बहुत्र अस्य सूत्रस्य प्रयोगः दृश्यते अनन्तरं विशेष ऋकारान्तधातवः झृष् झृष् अत्र शकारः इत्वर्णः सः धातुः षित् भवति झृ झृ इति रूपं ऋतः धातोः तद् पूर्वं दृष्टं ऋतः धातुः किं भवति ऋकारान्तस्य अङ्गस्य ऋकारान्तधातोः इकारादेशः भवति इत् ऋतः इत् इकारादेशः यदा ऋकारस्य स्थाने अन् आदेशः भवति तदा रेपः अपि परः भवति अतः इर् आदेशः ऋकारान्तस्य स्थाने इर् आदेशः अतः जृ प्लस् तिप् तत्र जृ प्लस् शन् प्लस् तिप् जृ तत्र ऋकारस्य स्थाने इर् आदेशं कृत्वा जर् इति रूपं जर् प्लस् शन् प्लस् तिप् अत्र किं भवति एते रेपान्तधातवः परवर्णः हल् पूर्ववर्णः इक्वर्णः हलि च इति सूत्रेण 8 77 क्षम्यतां 77 चिन्तयामि 77 तेन इकः दीर्घादेशं कृत्वा जीर्यति इति रूपम् अवगम्यते Thi- हम्म, This ritah it धातोः हम्म। अस्माभिः दृष्टं पूर्वम् एव कुत्र तिङन्त डाक्युमेण्ट् अस्ति किल धात्वादेः शः सः नो नः तत्र एव उक्तम् एतत् सर्वं किं भवति धातोः कृपया तिङन्तसूत्राणि पश्यतु तिङन्तसूत्राणि नम्बर् 1 भूवादयो धातवः सनाद्यन्ता धातवः धात्वादेः शः सः नो नः इति दोनं धातोः ऋत यद्धातोः दृष्टं किल 130 131 132 स्मरणीयम् एतत् सर्वं वाचस्पति ऋतः धातुः अस्ति वा भवादिगण धातोः पूर्वमेव एतत् सर्वं दृष्टं किं भवति धातोः अवगम्य स्मर्यते अवगम्यते किम्
ऋकारान्तधातोः इर् आदेशः भवति। इर् आदेशं कृत्वा जर् इति रूपम्। तदनन्तरं किं कर्तव्यम्? रेपान्तधातोः अलि च परवर्णः यदि अल् वर्णः तर्हि उपदा भूत इकार इकः स्थाने दीर्घादेशः भवति। तेन जीर्यति झीर्यति इति रूपम्। Remember, this sutras we have seen 71100. ऋतः धातोः उपदायाश्च उदोष्ट्यपूर्वस्य सर्वं दृष्टं भवति। यस्। Yes. अनन्तरं विशेषधातः अनिदित् धातः। अनिदित् इत्युक्ते किम्? वदतु। अनिदित्। Not end with it. Not an idit, not it. न इदित् अनिदित्। इदितो यदि धातुः इदित् भवति, इदितो धातोः सूत्रेण नुम् भवति। इदितो धातोः नुम् तेन सूत्रेण नुम् आगमः भवति। अत्र रञ्ज् धातुः अस्ति। उपधावर्णः तु नकारः एव। नकारस्य किम् अभवत्? ष्टुत्वम् एतत् कृत्वा रञ्ज् इति चवर्गः तत्र दृश्यते, किन्तु उपधावर्णः नकारः एव। किन्तु धातुः न तु इदित् धातुः, अनिदित् धातुः। अतः अनिदित् धातोः नकारस्य उपधानकारस्य कित् ङित् प्रत्यये परे लोपः भवति। Dhatu having upada nakara, not because of the dhatu being idit, and that upada nakara of a halanta dhatu will become lopa when it is followed by a kit or ngit pratyaya, very important sutram. Atra ranj plus shan plus tit, tena nakarasya lopah bhavati upada nakarasya तेन रज्य इति रूपं रज्यति, रज्यतः, रज्यन्ति। तद्वत् भ्रंशु धातोः भ्रंश इति धातुः शन प्रत्यये परे शन इति सार्वधातुक ङित् प्रत्ययः। अतः अत्र किम् अस्ति? उपदा नकारः अस्ति। उपदा नकारः अस्ति, तस्य लोपः भवति। अत्रापि रञ्। यद्यपि अत्र अनुस्वारस्य परस्वनः न भवति, अत्र नकारः एव। नकारस्य एव नश्च पदान्तस्य जरि सूत्रेण नकारस्य अनुस्वारादेशं कृत्वा भ्रंशु इति रूपम्। किन्तु प्रक्रियायां पूर्वे तत्र नकारः इति एव कृत्वा कार्याणि कर्तव्यानि। नकारस्य किं भवति? अत्र उपदा नकारस्य लोपः भवति, तेन दृश्यति। अवगम्यते? अनिदित् धातोः अतः उपदा नकारस्य भवतु। इदानीं यानि सूत्राणि वर्तन्ते तत्सर्वम् अत्र अस्माकं फार्मेट् द्वारा अत्र दत्तमस्ति। इदानीं पठामः। भवान् पठतु, प्लीस् रीड् सूत्रम्। ब्रश ब्लाश भ्रमु क्रमु क्रमु त्रसि त्रुटि लाशः। सूत्रं पूर्वं दृष्टं किल? पूर्वं दृष्टं 208। अत्र पुनः एकवारं विस्तारेण अत्र दत्तः अस्ति। पठतु। सूत्रेषु उक्तेषु धातुषु निम्नलिखिताः धातवः दिवादिगणे अन्तर्भवन्ति। अत्र कति धातवः सन्ति? बहवः धातवः सन्ति किल? मेनि धातुस् आर् देयर। तेषु
त्रयः धातवः एव दिवादिगणधातवः। ते के? ब्रह्म क्लं त्रस्। एते एते वा इति सूत्रेण शन प्रत्ययः विकल्पेन भवति। शन शन विकल्पेन भवति। शन न भवति चेत् शप् भवति। अतः ब्रह्मो क्लमो त्रस् इति एतेनां द्विरूपम् अस्ति। पठतु काशिका वृत्ति। टु भ्राश्र टु भ्राश्र दीप्तौ भ्रमु अनवस्थाने भ्रमुच्छलने द्वयोरपि ग्रहणम् क्रमोपादविक्षेपे क्लमु ग्लानौ त्रसीम् उद्वेगे त्रुटिच्छेदने लश खान्तौ इतेभ्यो वा श्यं प्रत्ययो भवति ग्लानि। न तत् नावश्यकम्। अत्र दिवादिगणे एते धातवः एव त्रयः धातवः भ्रमु क्लमु त्रसि। पूर्वं दृष्टमेव, अतः उदाहरणं पश्यामः। भ्रमु अनवस्थाने। पठतु वाचस्पति। भ्रमोमनवस्थाने दिवादिः परस्मैपदी भ्रम प्लस ति भ्रम प्लस शप प्लस ति भ्रमति कर्तरि भ्रम प्लस सार्वधातुके शप् सूत्रेण शप् प्रत्ययः भवति। विकल्पेन शन् शं योजयित्वा भ्राम्यति भ्राम्यति। कथं भ्राम्यति भवति? क्षमामष्टानां दीर्घशन् इति अङ्गसूत्रेण अङ्गस्य दीर्घादेशः। एतत् सूत्रमपि अस्ति अत्र एव। अवगम्यते? क्लमु इदानीं क्लमु पठतु। क्लमुग्लानौ दिवादिः परस्मैपदी क्लम प्लस ति क्लम प्लस शप प्लस ति क्लामति क्लम प्लस ति क्लम प्लस श्यम प्लस ति क्लाम्यति। अत्र दीर्घत्वं क्षमामष्टानां शनि 7374 सूत्रेण न भवति, किन्तु ष्टिवु क्लमु चमांशिति सूत्रेण भवति। अत्र ओके, पठतु तृतीय उदाहरणम्। त्रसिम् उद्वेगे दिवादिः परस्मैपदी त्रस प्लस ति त्रस प्लस शप प्लस ति त्रसति त्रस प्लस ति त्रस प्लश्यन् प्लस ति त्रस्यति इति रूपद्वयम्। यथोनुपसर्गात् एतदपि दृष्टम्। अनुपसर्गात् यस् धातोः शन् विकल्पेन भवति। कृपया पठतु वृत्तिः काशिका। कर्तरि सार्वधातुके प्रत्यये परे अनुपसर्गात् यस् धातोः श्यन् विकरण प्रत्ययः विकल्पेन भवति। अवगम्यते? आम्। पठतु। यस्मिन् प्रयत्ने यं दिवाद्गणस्य धातुः अस्मात् धातोः दिवाद्भ्यः श्यम् इत्यनेन नित्यं श्यं प्रत्यये प्राप्ते वर्तमानसूत्रेण सह विकल्प्यते। श्यन् प्रत्ययस्य अभावे औत्सर्गिकरूपेण कर्तरि शाप् 3168 इत्यनेन शप् प्रत्ययः भवति। यस् धातुः उपसर्गेण सह आगच्छति चेत् अस्य सूत्रस्य प्रसक्तिः नास्ति। अतः उपसर्गपूर्वस्य यस् धातोः नित्यं श्यं प्रत्ययः भवति। यथा आयस्यति प्रयस्यति। अत्र एकम् एव रूपम्। यदि सं भिन्न
उपसर्गः वर्तते तर्हि शन एव भवति न तु शप्। Clear? Please read the English translation also. The pratyasyan is optional ordained after the dhatu yes to strive when it is used without an upasarga and when a sarvadhatka affix denoting an agent follows. Then you yes plus step. Yes plus T, yes plus sha plus T, yes T, yes plus T, yes shan plus T, yes yati. शप् केन सूत्रेण भवति? कर्तरि Sarvadhatka shab 3168 3168. पठतु संयसश्च Sannyasashta. Sannyasashta. अत्र यशोनुपसर्ग। Yasodapasarga. Yes. Yasodapasarga 3170. Iti sutrena yaha shyam pratyayaha vikalpyate. Saha shyam pratyayaha sam upasargika yas dhato bhavati. Iti punaha uktam asti. अतः एतत् सूत्रं सम उपसर्गिक यस् धातोः विषये शं प्रत्ययस्य विकल्प विधानस्य नियमनं करोति। एतत् मया लिखितं गतवर्गे किल? I wrote this in the last class. Remember? Yes, I wrote this. Explain in the last class. Please see that. Okay. Let it be there. I will put it here. Please read the English one. The affix shyam is optional ordained after the dhatu yes to strive when it is preceded by some pasarga. And when a sarvadhatka affix denote an agent follows. Some Please read. plus yes plus T, some plus yes plus shap plus T, some plus yasati, some yasati. Yes plus मकारस्य किम् अभवत्? उपसम् इति उपसर्गः न तु धातु। धातु अस्ति यस्। उपसर्गिक मकारस्य मोनुस्वारः। यश्च पदान्तस्य जलि न तु मोनुस्वरः। क्षम्यतां मोनुस्वरः अपदान्तमकारस्य एव तत्तु पदान्तमकारः किं भवति? मोनुस्वारः तेन अनुस्वारः 8323 किल? तद्वत् एव सं यस्यति इति सम् उपसर्गिक यस् धातोः शन विकल्पेन भवति अतः रूपद्वयं सं यसति सं यस्यति। व्यतिरेक उदाहरणं यदि अन्यः उपसर्गः भवति तर्हि शन प्रत्ययः एव भवति। तत्र शप् विकल्पेन शप् प्रत्ययः विकल्पश शन प्रत्ययस्य विकल्पत्वं नास्ति इत्युक्ते शन एव भवति। आम् उपसर्गिक आस्यति आयस्यति प्रयस्यति इति अवगम्यते? In case of other prefixes, shyam is a must. Shan is a must. विकल्पेन न भवति शन भवति एव. Okay.
हम्म? ज्ञाजनोर्जा कृपया पठतु एतदपि मया उक्तं ज्ञाजनोर्जा ज्ञाधातोः जन्धातोः शिति प्रत्यये परे जा आदेशः काशिकावृत्ति पठतु ज्ञा जन इत्येतयोः जादेशः भवति इत्येतयोः ज्ञाजन इत्येतयोः इत्येतयोः इति एतयोः ज्ञा इत्येतयोः ज्ञाजन इत्येतयोः जादेशः भवति इषिति परतः जनेः दैवादिकस्य ग्रहणम् कः अर्थः व्हाट इज द मीनिंग जनेः दैवादिकस्य ग्रहणं दैव इत्युक्ते किं देवता दैवं No, no. This is from Divadigana. Divadi. दिवादिगणस्य दिवादि शब्दस्य तद्धितरूपं दैवादि दैवादिगणस्य ग्रहणं जन् धातुः जुगोत्यादिगणे अपि वर्तते तस्य ग्रहणं नास्ति अत्र दिवादिगणस्य धातोः एव जन् धातोः एव जा भवति न तु जुगोत्यादि धातो जन् धातोः जुगोत्यादि रूपं तत्र जजन्ति जजातः जज्ञन्ति इति रूपं लट्लकाररूपं किन्तु अत्र जायते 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 इति रूपम् अवगम्यते अवगम्यते Um, प्लीज रीड मीनिंग प्लीज रीड cha is the adesha for ja dhatu kriyadihi, jan dhatu divadihi, when shit pratyaya follows. ja is the adesha for nya dhatu rent conjugation and jan dhatu divadi conjugation when shit pratyaya follows tena jani iti dhatu pradurbhave to be born please read all these things I taught you I'm asking you to read you have to remember Chetan thoroughly Jam plus lat. Jam. How could we say plus Sanskrit? um yeah that is one word is I have that Bhaskara Harit what is that book uh, Leelavati. There's a mathematics book. I think it is there. Okay. I'll check No that problem. and tell you. Word for plus addition. Okay. Jam plus We don't lat. have addition here. We say paraha. Jan dhatoho paraha pratyaha ta bhavati. Okay. Jam parahata. Jam parahashyam parahata. Is like that? Yes. Ja parahaya parahata. Jaya parahata. Jaya parahate jayate. जायते टटकाते पदानां तेरे सूत्रेण जायते जन् धातोः स्थाने जा आदेशः तद्वदेव जायते जायेते जायन्ते लङ् रूपम् अजायत वदतु लङ् रूपम् Ajayatam. Ajayata. त इतामन्त आत्मनेपदेषु Ajayata. Ajayetam. Ajayanta. अजायन्त Ajayatah. Ajayetam. Ajayadvam. अजायध्वं Ajaye. तदेव अस्ति अजाये Ajaye. Ajayavahe. Ajayamahe. Ajayamahe. अजाया वहि अजायामहि अनन्तरं मिदेर्गुणः किं भवति मिदेर्गुणः मिद् धातोः मिद् दिवादिगणधातुः
यद्यपि शन भवति तथापि अंगकार्यं भवति एव। विधेये गुणः विद्धातोः अंगस्य गुणः भवति कदा शिति प्रत्यये परे। कृपया पठितां पठतु वृत्तिः। Ikara of mit dhatu is replaced by a guna later when shit pratyaya follows. वृत्तिः संस्कृते विधेये अंगस्य रीड। Guna. Midehangasya eko guno bhavati shiti pratyaye parataha. Do you understand? See, Yes. yes. What is the thing here to be understood? Even when sarvadhatuka apit pratyaya pare angasya एकः स्थाने अंगकार्यं भवति तदेव विशेषः अस्ति। निधेर्गुणः पठतु। Mid paratah lat, mid paratah tip, mid paratah shyam paratah tip, mid paratah ya paratah ti medyati. मेद्यति 73 मेद्यति 7382 मिधेर्गुणः 7384 सार्वधातुकार्धधातुकयोगो 7386 पुगन्तलघुपदस्य च किल। इदानीम् ओकारान्त धातवः कति धातवः सन्ति? चत्वारः धातवः। तेषां किं भवति? लोपः भवति शनि प्रत्यये परे। पठतु वृत्तिः। ओकारान्तस्य अंगस्य शनि परतो लोपो भवति। कस्य लोपः? ओकारस्य लोपः अलोन्त्यस्य इति परिभाषया। अंगः अंगं तु धातुः धातोः ओकारान्त धातोः लोपः भवति इत्युक्ते अन्त्यवर्णस्य ओकारान्तस्य अंगस्य अन्तिमवर्णः ओकारः तस्य लोपः भवति शनि प्रत्यये परे। Okay. अलोन्त्यस्य परिभाषा you have to apply. That is understood. Please read. Meaning. Okara of the dhatu, which is an anga, becomes lopa when followed by shan pratyaya. कृपया पठतु। शो तनुकरणे sharpening. शो परतः लट, शो परतः तिप, शो परतः श्यम परतः तिप, शकार परतः य परतः ति श्यति। ओतो शनि सूत्र संज्ञा पश्यतु 371 7381 ओतो शनि 71 71 not 81. तंत्री 81 तु निधेर्गुणः एतत्तु 7371 ओतोष्यति। दो अवकण्डने टु कट तस्य रूपं किं? पठतु। दो परतः लट, दो परतः तिप, दो परतः श्यम परतः तिप, दकार परतः य परतः ति दियति। शो अंतःकर्मणि 3771 also there. The number is wrong. 73 there. 73 70 71 171 there also. ओके पठितम्। सो परतः लट, सो परतः तिप, सो धात्वादेगे शः सः औपदेशिक धातुः औपदेशिक धातुः शो आदिश्च शकारस्य सकारादेशो भवति धात्वादेगे शः सः इति सूत्रेण किल। सो प्लस टिप पठतु। सो प्लस टिप, सो प्लस श्यम प्लस टिप, सकार प्लस या प्लस ति
स्यति छो छेदने to cut. Please read. चो प्लस लट चो प्लस तिप चो प्लस श्यम प्लस तिप चो छकार प्लस श्यम प्लस य प्लस ति क्षति क्ष्यति क्ष्यति क्षति क्ष्यति क्ष्यतः क्ष्यन्ति अनन्तरम् अनिदिताम् अलः उपधायाः इति पश्यतु अनिदिताम् न इदित् अनिदित् अनिदिताम् इति षष्ठी विभक्ति बहुवचनम् अनिदित् शब्दस्य प्रातिपदिकम् अलः तदपि षष्ठी विभक्तिः एव अनिदिताम् अलः उपधायाः तदपि षष्ठी विभक्ति एव ङिति कित् अथवा ङित् प्रत्यये परे किति प्रत्यये परे किं भवति अनुवृत्तिः अस्ति न लोपः न लोपः इत्युक्ते नकारस्य लोपः अनिदिताम् अनिदित् धातोः अलन्त अनिदित् धातोः उपधायाः उपधा नकारस्य कित् ङित् प्रत्यये परे लोपः भवति तदेव सूत्र सम्पूर्णसूत्रम् अनिदितः अनिदिताम् अलः अङ्गस्य उपधायाः इति न लोपः न लोपः इति नकारस्य लोपः इति सूत्रम् इदानीं वृत्तिः पठिताम् प्लीस् रीड् अनिदितामङ्गानां हलन्ताम् उपधायाः नकारस्य लोपः भवति ङिति प्रत्यये परतः अंडर्स्टैंड अवगम्यते यस not well you follow not very well okay, what's the problem अनिदिताम् अंगानां प्रत्ययस्य कृते किम् अङ्गं धातुः कीदृशः धातुः अल् अन्त धातुः तस्य उपधावर्णः नकारः अतः अलन्तानाम् उपधायाः नकारस्य अलन्त धातोः अल् अन्त धातोः उपधा नकार भूत अल् अन्त धातोः पुनः अनिदिताम् अस्ति अन्यविशेषः कीदृशः धातु अनिदिताम् अनिदितः धातुः अनिदितः अल् अन्त धातोः उपधा नकारस्य लोपः भवति dhatu which is not a idit dhatu meaning the nakara which is there in the upada is not because of that dhatu being an idit but nakara is there right that nakara will become lopaha when followed by kit or nit pratyaya understand yes any doubts what is the problem doubt any please ask now understand now read the meaning you will halanta understand English halanta anidit dhatus you having understand right upada what is alantanidit dhatu ending with hal a consonant. Okay. And dhatu is also anidit. Anidit means dhatu is not idit. Idit dhatu will get nummagama. When you say anidit, the dhatu having nakara in the upada, but it is not because of num. Understand? That is the importance of anidit. And nakara, where is the nakara? Upada. Penultimate letter of the dhatu. And what is the last letter of the dhatu? Al. Consonant. Alanta धातुः उपदा नकारभूत हलन्त धातुः नकारः तत्र इदितो नुम् धातुः सूत्रे न तत्र आगतं किन्तु धातुः अनिदित् धातुः अनिदित्वात् नकारः इदितो नुम् धातुः न भवति नकारः स्वभावेन तत्र अस्ति एव धातोः
उपदा वर्णः नकारः उदाहरणार्थं पश्यतु अत्र धातुः अस्ति रञ्ज् इति धातुः औपदेशिकधातुः धातुपाठे दृश्यते तत्र इति इत् वर्णः उपदेशे अनुनासिक इत् तस्य लोपः भवति रञ्ज् इति धातुः तत्र उपधावर्णः कः ञकारः कथं ञकारः तत्र आगतम् ञकारात् पूर्वं तत्र नकारः एव आसीत् नकारस्य किम् अभवत् नश्च पदान्तस्य जलि इति सूत्रेण उपधानकारस्य अनुस्वारादेशः अनन्तरम् अनुस्वारस्य इ परस्वर्णः तेन रञ्ज् इति कृतम् किल अंडर्स्टैण्ड् अतः पूर्वं किम् आसीत् रञ्ज् एव अस्ति अतः नकारः एव अस्ति इति ज्ञातव्यम् यद्यपि धातोः रूपं रञ्ज् तथापि उपधा वर्णः नकारः अस्ति इति ज्ञातव्यम् प्लीज अंडरस्टैंड दिस अपदान्त नकार नश्च पदान्तस्य जले इस् इन् त्रिपादी अनुस्वारस्य इ परस्वर्णः also in tripadi so those tripadi sutra to be applied after applying all the sutras so in the beginning itself you cannot take you do tripadi apply tripadi and then do the sutras before Anityahala kutra asti. This is in the Adhigara 6415024. Right? This is in 6th Sapada Saptadhyay. Therefore, here we have to take it as Nakara only. We cannot take Nakara. If we take Nakara, then what will happen? Then, can you apply the Sutra 6474 Anitya? Upada is not Nakara, you will say. No. That Upada Nakara was there. After applying E323, that is Nasya Padantasya Jali and Anuswara E Parasavanaha, that has become Nikara. That is in Tripadi. For this sutra to be applied first and then only Tripadi Sutra. When this sutra is to be applied, Nakara only it will see. Right? And Nakara it will see and Nakara will go away. Therefore, when it comes to Tripadi, Nakara itself is not there. Understand? Yes. Yes or no? Yes. Yeah. Please read now. Step by step. Range plus slut, range plus tip or t, range plus yen plus tip. Here mistake. This I have to put like this. Range. Okay. Range plus yen plus tip plus t. Tiparte. Dhatuhu ubepadi. Atah yo tiparte. Yes. Raj plus ya plus t plus t. What happened here? Upadanakarasya dhatuhu alanta dhatuhu anidit dhatuhu nakaraha natu iditvat bhavati atra. Upadanakara asti tasya nakarasya lopaha kena sutrena 6424. यदि अत्र ञकारः अस्ति पश्यतु अत्र ञकारः अस्ति तस्य लोपः न भवति ञकारः कदा भवति नश्च पदान्तस्य जलि अनुस्वारयसि तत्तु त्रिपादि सूत्राणि कथं तत् भवति अत्र अतः नकारः एव अस्ति इति मन्तव्यं मत्वा नकारस्य लोपः कृत्वा त्रिपादी सूत्राणां कृते नकारः नास्ति एव अतः नश्य पदान्तस्य जलि will not apply understand yes तेन रूपं रज्यते अथवा रज्यति उभयपदि branch dhatu please read here also same thing to be understood what is a nakara apadanta nakara what will happen to nakara nashya padantasya jali by that anuswara right it becomes branch that is what you see but we have to take that anuswara to be nakara understand anuswara comes in tripadi we cannot apply that in the beginning after applying this sutra and all only that sutra can be applied please read branch plus slut branch plus tip branch plus shyam plus tip brush plus ya plus t brushyati तदेव रूपं उपदानकारस्य लोपः भवत्
Anaditam alhavpadayah giti. Please note this is an important sutram. Understand this very well. Right? Yes. Any doubts? No. This Divadigana is completed. Next we have Samprasana Dhatus and Shamamashtanam. I think we will do in the next class. We'll complete. Okay. Yes. I sent this document to you. Videos are there. Please follow. Completed document. You can check in the group I sent. Om Purnamadah Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Dhanyawad. धन्यवाद।